स्वामी विवेकानंद कृत श्री शिव स्तोत्रम। निखिल भुवन जन्म स्थेम भंग प्ररोह अकलित महिमानः कल्पिता यत्र तस्मिन् सुविमल गगनाभे द्विष संस्थेऽप्यनीशे सुविमल गगनाभे द्विष संस्थेऽप्यनीशे मम भवतु भवेऽस्मिन् भासुरो भावबन्धः मम भवतु भवेऽस्मिन् भासुरो भावबन्धः। निहत निखिल मोहे धीशता यत्र रूढा प्रकटित परप्रेम्णा यो महादेव संज्ञः। अशिथिल परिरम्भः प्रेमरूपस्य यस्य अशिथिल परिरम्भः प्रेमरूपस्य यस्य हृदि प्रणयति विश्वं व्याजमात्रं विभूत्वं हृदि प्रणयति विश्वं व्याजमात्रं विभूत्वं। वहति विपुलवातः पूर्वसंस्काररूपः विदलति बलवृन्दं घूर्णितेवोर्मिमाला प्रचलति खलु योग्मं युष्मदस्मत्प्रतीतं प्रचलति खलु योग्मं युष्मदस्मत्प्रतीतम् अतिविकलितरूपं नौमि चेतं शिवस्थम् अतिविकलितरूपं नौमि चेतं शिवस्थम्। जनकजनितभावो वृत्तय संस्कृताश्च अगणन बहुरूपा यत्र जैको यथार्थः। शमित विकृतिवाते यत्र नान्तर्बहिश्च शमित विकृतिवाते यत्र नान्तर्बहिश्च तमः हरमीडे चेतवृत्तिर्निरोधम् तमः हरमीडे चेतवृत्तिर्निरोधम्। गलिततिमिरमालः शुभ्रतेजप्रकाशः धवलकमलशोभः ज्ञानपुञ्जाट्टहासः यमि जनहृदि गम्यो निष्कलोऽध्यायमानः यमि जनहृदि गम्यो निष्कलोऽध्यायमानः प्रणतमवतु मां सः मानसो राजहंसः प्रणतमवतु मां सः मानसो राजहंसः। दुरितदलनदक्षं दक्षजादत्तदोषं कलितकलिकलङ्कं कम्रकल्हारकान्तं परहितकरणाय प्राणप्रच्छेदप्रीतं परहितकरणाय प्राणप्रच्छेदप्रीतं नतनयननियुक्तं नीलकण्ठं नमामः। नतनयन नियुक्तं नीलकण्ठं नमामः। नतनयन नियुक्तं नीलकण्ठं नमामः।